नमो निरङ्गनगिरिदेवते तस्कराणां पतगे नमो नमो वञ्जते परिवञ्जते स्तायूणां पतगे नमो नमो निजेनमे परिचरायारम्यानां पतगे नमो नमस्त्रगामिभ्यो जिगागं सद्यो मुष्णदां पतगे नमो नमादिमभ्यो नक्तं जरभ्य प्रकृन्दानां पतगे नमो नमः उष्णेदिने गिरिचराय कुलुञ्जानां पतगे नमो नमः विषमभ्यो दन्भाविभ्यो नमो नमः दन्भानेभ्यः प्रतिददानेभ्यो नमो नमः गच्छभ्यो सृजभ्यो नमो नमोऽभ्यो विद्यभ्यो नमो नमः आसीनेभ्यः शगानेभ्यो नमो नमः समभ्यो जाग्रभ्यो नमो नमः तिष्ठभ्यो दामभ्यो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमो अश्वेभ्यो समदिभ्यो नमः नमः व्याधिनेभ्यो विविद्यन्तेभ्यो नमो नमः उगणाभ्यस्त्रगं हरेभ्यो नमो नमः सेभ्यो गत्सपतिभ्यो नमो नमो व्रातेभ्यो व्रातपतिभ्यो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमो मघभ्यः क्षुल्लकेभ्यो नमो नमो रतिभ्यो रतेभ्यो नमो नमो रते रतपतिभ्यो नमो नमः सेनाभ्यस्तेनादिभ्यो नमो नमः तत्रभ्यः सङ्ग्रहेद्रभ्यो नमो नमः तट्टभ्यो रथकारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमः तेभ्यो निषादेभ्यो नमो नमः यशगृभ्यो धन्मगृभ्यो नमो नमः मृगयुभ्यः स्वनिभ्यो नमो नमः स्वभ्यः स्वपतिभ्यो नमः नमो भवाग च रुद्राग च नमः सर्वाग च पशुपतगे च नमो नीलग्रीवाग च सिद्धिकर्णाग च नमः कवर्तिने संयुक्तकेशाग च नमः सहस्राग च सततन्वने च नमो गिरिजाग च जिभिष्टाग च नमो मेडुष्टभाग च टुपते च नमो क्रस्वाग च वामनाग च नमो बृहते च वर्णीगते च नमो वृद्धाग च संवृद्धने च नमो अग्र्याग च प्रथमाग च नमः आसवेजाजिनाग च नमः शीघ्र्याग च सेभ्याग च नमः ऊर्व्याग जावत्वन्याग च नमस्त्रो तस्याग च दीप्याग च नमो ज्येष्ठाग च गनिष्ठाग च नमः पूर्वजाग च परजाग च नमो मध्यभाग च अपकल्पाग च नमो जगम्याग च पुत्रगाग च नमः सोऽभ्याग च प्रतिसर्याग च नमो याम्याग च क्षेम्याग च नमो पूर्वर्याग च कल्याग च नमः श्लोक्याग च प्रधान्याग च नमो न्याग च गट्याग च नमः स्रवाग च प्रतिस्रवाग च नमः आसुरेणाग च आसुरदाग च नमः सूराग च बिन्दते च नमो पर्मिणे च वरोतिने च नमो बिल्बिने च कवचने च नमः श्रुताग च श्रुतसेनाग च नमो दुन्दुभ्याग च गणन्द्याग च नमो दृष्टवे च प्रभृताग च नमो दूताग च प्रगिताग च नमो निरङ्गिने